प्रभातं मङ्गलाचरणं कुर्मः। ॐ विश्वानि देव सवितर्तुरितानि परासु वा यद्भद्रं तन्न आसु वा यस्य ज्ञानदया सिन्धोरगाधस्यानघागुणाः सेव्यतामक्षयो धीराः सश्रिये चामृताय च। नमः सर्वेभ्यः भवद्भ्यः श्रोतृभ्यः। अस्माभिः गते पाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयम् अमरकोशः इत्याख्यस्य ग्रन्थस्य तत्र प्रथमकाण्डस्य स्वर्गवर्गं पठन्तः स्मः। अस्य वर्गस्य पञ्चत्रिंशः पाठः अस्माकं क्रमे प्रवृत्तः। पञ्चत्रिंशस्य पाठस्य च षट्त्रिंशः श्लोकः अस्माभिः पठितः। तत्र अष्टानां सिद्धीनां कानिचन नामानि तत्र उक्तानि। विभूतिः, भूतिः, ऐश्वर्यम्, अणिमादिकम् अष्टधा इति तत्र उक्तं। किञ्च उमायाः सप्तदश नामानि, तेषु नामसु पञ्चषाणि नामानि गते पाठे पठितानि। उमा, कात्यायनी, गौरी, काली, हैमवतीश्वरा इति। एषः पञ्चत्रिंशः पाठः प्रवृत्तः अभूत्। अधुना अस्माकं क्रमे अमरकोशः इत्याख्यस्य ग्रन्थस्य प्रथमकाण्डस्य स्वर्गवर्गस्य षट्त्रिंशः पाठः आरब्धो भवति। तत्र आम्, सप्तत्रिंशः च श्लोकः पठ्यते। अ, उमायाः सप्तदश नामानि यानि वर्तन्ते तेषु नामसु शिवा, भवानी, रुद्राणि, शर्वाणि, सर्वमङ्गला, अपर्णा, पार्वती, दुर्गा, मृडानी, चण्डिकाम्बिका इति इति भगवत्याः इमानि नामानि अद्य वयम् अत्र पश्यामः। आम्, तर्हि तत्र शिवा एकक्षणम्। हा, शिवा इति अस्मिन् विषये कथयति पश्यन्तु। शिवयति अत्र पश्यन्तु। नाम शिवं करोति इत्यर्थः। शिवं या करोति सा शिवा भवति। शिवयति इत्यत्र शिव इति नामधातोः तत्र वस्तुतः एषः प्रयोगः भवति। शिवयति, शिवं करोति अथवा शिवम् आचष्टे। तत्करोति तदाचष्टे इति चुरादिगणसूत्रेण, चुरादि वा भुवादिगणसूत्रेण तत्र णिच् प्रत्ययः क्रियते। कस्मिन् अर्थे? तत् करोति अर्थात् शिवं करोति, तत् आचष्टे अथवा शिवम् आचष्टे। अत्र आचष्टे इति प्रसङ्गः तु न, परन्तु करणप्रसङ्गः तु अस्ति एव। नाम शिवं करोति इति अर्थे शिवशब्दात् णिच् प्रत्ययः भवति, तस्य इ अवशिष्यते। शिव इ ततः शिव इत्यत्र वकारोत्तरवर्तिनः अकारस्य अतो लोपः इत्यनेन लोपः भवति। शिबि इति धातुः जायते। तस्य तदेव णिजन्तत्वात् सनाद्यन्ताधातवः इत्यनेन धातुसंज्ञायां ततः लटि तिपि शपि गुणे अयादेशे च शिवयति इति रूपं सिद्धं भवति। सम्यक्। एवमेव एतादृशाः अन्येपि नामधातवः निर्मातुं शक्यन्ते। इति व्युत्पत्तिः उक्ता। नाम क्रियापदं उपयुज्य व्युत्पत्तिः उक्ता। वस्तुतः शिवम् अस्याः, शिवम् अस्ति अस्याः इति शिव इति शब्दात् तत्र नाम तद्भवति खलु। शिव इति शब्दात् मतुबर्थः, मतुबर्थकः अत्र प्रत्ययः भवति। सः प्रत्ययः भवति अच्। अर्ष आदिभ्योच् एतेन तदस्यास्त्यस्मिन्निति मतुप् इति तत्र मतुप् प्रत्ययः विधीयते। क्षन्तव्य, अच् प्रत्ययः विधीयते। तर्हि शिव अच् यस्य चेत्यनेन वकारोत्तरवर्तिनः अकारस्य लोपः भवति। शिव अ शिव
ततः अजाद्यतष्टाप् इत्यनेन टाप् भवति शिवा इति रूपं सिद्धं भवति। किञ्च शिव इति शब्दः तु शी इति धातोः उणादिसूत्रेण वन् प्रत्ययान्तः शिवशब्दः निपात्यते। निपातनवशादेव धातोः ईकारस्य ह्रस्वः इकारः च तत्र भवति। शिवम् अर्थात् मङ्गलम् तत् अस्ति अस्याः। सर्वदा मङ्गलरूपा सा भवति, यस्याः च कारणात् सर्वत्र मङ्गलमेव जायते, तादृशी सा शिवा भवति। शिवो वा अस्ति भर्तृत्वेन यस्याः, नाम यस्याः शिवः पतिः अस्ति। तादृशः तादृशी एषा शिवा अपि भवितुम् अर्हति, नाम एवमपि व्युत्पत्तिः स्वीकर्तुं शक्यते। शिवं भद्रं शिवः शम्भुः शिवा गौरी शिवा भया इति शाश्वतः। शाश्वतः कश्चन जनो वा अथवा ग्रन्थनाम वा एतत्तु द्रष्टव्यम्। पुंयोगे तु शिवी, पुंयोगादाख्यायाम् शिवस्य पत्नी इति अर्थे तु शिवी इत्यपि इति प्रयोगः तत्र भवति इति। अस्तु, तथापि अत्र तु मूले पाठः शिवा इति टावन्तः दृष्टः, तस्य व्युत्पत्तिप्रकारः च सूचितः एव। ततः भवानी इति अस्ति। महोदय नमस्कारः महोदय। आम् शिवा शिवी द्वयोः स्त्रीलिङ्गशब्दः किल? आम्, शिवी इति ईकारान्तः, शिवा इति नीप् नीप् अस्ति वा शिवी इत्यस्मिन्? न न ङीष् पुंयोगादाख्यायाम् ओ अस्तु। तेन ङीष् भवति। यदि पुंयोगविवक्षा अस्ति तर्हि पुंयोग नाम तस्य कस्य कस्यचन केनचन पुरुषेण योगः, नाम पतिपत्नीसम्बन्धः यदा। अस्तु तर्हि शिव शिवी इति वदामः वा? न न, हा, वस्तुतः शिवी इत्यपि प्रयोगः, शिवा इत्यपि प्रयोगः, किञ्चित् अर्थभेदेन तावदेव। शिवा तु नाम शिवम् अस्ति अस्याः, अथवा शिवः अस्ति अस्याः। शिवं नाम कल्याणम् इति अर्थे मतुबर्थकः अच् भवति, नाम कल्याणम् अस्ति अस्याः, शिवम् अस्ति अस्याः इति अर्थे अच् प्रत्ययः भवति, शिवशब्दः सिद्ध्यति, ततः टाप् शिवा। एवमेव शिवः पतिः अस्ति अस्याः इति विवक्षया शिव इति शब्दात् पुनः तदेव मतुबर्थकः अच् एव भवति। शिव यस्येति चैत्यनेन वकारोत्तरवर्तिनः अकारः, अकारस्य लोपः पूर्वदेव शिव शिव ततः टाप् शिवा इति सिद्ध्यति। परन्तु पुंयोगादाख्यायाम् इत्यपि काचित् व्यवस्था अस्ति। पुंयोगे गम्यमाने तत्र ङीष् भवति। यथा देवदत्तस्य पत्नी देवदत्ती, गोपस्य पत्नी गोपी, रामस्य पत्नी रामी, एवं शिवस्य पत्नी शिवी एवमपि भवितुम् अर्हति। यद्यपि मूले तु शिवा इत्येव पाठः अस्ति श्लोके, अत्र पश्यन्तु। अतः अस्य सिद्धिः उक्ता। एषः तु एकः अन्यः विचारः उच्यमानः वर्तते ग्रन्थकारेण, नाम शिवी इत्यपि प्रयोगः पुंयोगविवक्षायां सिद्ध्यति इति भावः। महोदय एकः प्रश्नः, पुंयोगे तु शिवी इति पुंयोगे विवक्षायाम् इत्युक्ते वाक्ये प्रयोगे यदा कुर्मः वा? न न, वाक्यप्रयोगः न। इदानीं तद् स्त्रीप्रत्ययप्रकरणे वयं पठिष्यामः। पुंयोगादाख्यायां यदा कस्याश्चित् स्त्रियः केनचन पुंसा योगः नाम सम्बन्धविशेषः भवति, तदा तत्र स्त्रीत्वविवक्षायां ङीष् इति प्रत्ययः भवति इति भावः। तर्हि पुंयोगाः बहुभिः प्रकारैः सम्पद्यन्ते। एकस्याः स्त्रियः जीवने पुरुषस्य योगः अथवा सम्बन्धः, पुरुषेण सम्बन्धः बहुभिः प्रकारैः सम्भवति। यथा पितुः पिता कश्चन भवति, सः एकः पुरुषः, तेन सह जन्यजनकभावसम्बन्धः। पतिः भवति, पुत्रः भवति, भ्राता भवति। एतादृशः योगः सम्बन्धविशेषः तत्र
पुंयोगः इति उच्यते। अतः तादृशपुंयोगविवक्षायां तत्र उदाह्रियते ग्रन्थेषु कौमुद्यादिषु गोपस्य स्त्री अथवा गोपस्य पत्नी गोपी इति। तद्वत् शिवस्य पत्नी शिवी इत्यपि तत्र सम्भवति। पुंयोगः एतेन एवम् अवगन्तव्यः। अस्तु महोदय। कौमुद्याम्। महोदय क्षम्यतां महोदय महोदय गतवर्गे अपि भवान् उक्तवान् आसीत् महोदय ईश्वरस्य पत्नी ईश्वरी। हा ईश्वर इत्युक्ते स्वयमेव तस्य ऐश्वर्यम् अस्ति आम् एवं न महोदय। आम् आम् धन्यवादः। तथा स्त्रीप्रत्ययप्रकरणं कौमुदीग्रन्थानुसारं वयं पठिष्यामः। नाम तत्र कौमुद्याम् अस्माकम् अद्यत्वे पाठः चलति शब्दाधिकारे। तत्समाप्य अव्ययप्रकरणं ततः वयं स्त्रीप्रत्ययप्रकरणं यदा पठिष्यामः तदा क्रमेण सूक्ष्मः विचारः तत्रापि तत्र एते आगमिष्यन्ति। तेन स्पष्टता भविष्यति। तथापि अस्तु, अधुना जिज्ञासा उत्पन्ना चेदपि वयं समाधानं प्राप्तुं शक्नुमः एव। अग्रिमः शब्दः अस्ति रुद्राणी भवानी इति। भवानी विषये एकं प्रसिद्धं सूत्रम् अस्ति। व्याख्याता तत्र इङ्गितं कुर्वन् अस्ति। इन्द्रवरुण इति समग्रं सूत्रं भवति। इन्द्रवरुण भव शर्वरुद्रमृडहिमारण्य यव यवनमातुलाचार्याणामानुकू इति। अत्र इन्द्रादयः केचन शब्दाः पठिताः सन्ति। तत्र भवशब्दः अपि अस्ति। इन्द्र वरुण भव। इन्द्रादयः ये शब्दाः सन्ति एतेभ्यः स्त्रीत्वविवक्षायां ङीष् इति भवति। आनुक् इति च प्रत्ययः भवति पुंयोगे गम्यमाने। पुंयोगादाख्यानम् इत्यतः तत्र पुंयोगात् इति अनुवर्तते। अष्टाध्याय्याम् इतः साक्षात् प्राक्तनं सूत्रमेव पुंयोगादाख्यायम् इति भवति। तर्हि भवशब्दात् ङीष् अपि च भवशब्दस्य आनुक् इति आगमः भवति। आनुक् इति आगमस्य आन् इति अवशिष्यते। तर्हि प्रकृते भाव आन् इ भवान् इ भवानी सुप्रत्ययः तस्य च हल्न्यादिना लोपः। भवानी नाम भवस्य पत्नी भवान् तदेव, अथवा भवस्य स्त्री एतत् पश्यन्तु। भवस्य स्त्री भवानी इति भवति। अपि च अत्र भवस्य स्त्री सा पत्नी प्रकृते प्रसङ्गानुरोधेन पत्नी एव अस्ति पार्वती शिवस्य। अतः एतादृशी व्युत्पत्तिः स्वीक्रियते। क्वचित् पुत्री वा हा, तत्र माता वा एवं रीत्यापि पुंयोगः अत्र स्वीक्रियते। अस्तु। हा महोदय आदिवृद्धि कथं कथम् अभवत्? कुत्र? भव भा ओ भव भवा इत्येव अस्ति। अस्तु अस्तु धन्यवादः। आदिवृद्धिः नास्ति। भव आनुक् आनुक् एतस्य आन् अवशिष्टं। भव आन् इ भवामि। इन्द्रवरुण इति सूत्रेण कार्यद्वयं कृतम्। एकं तु ङीष् प्रत्ययविधानम्, अपरं भवशब्दस्य आनुक् इति आगमः। अग्रे कथयति कुत्र अत्र पश्यन्तु। अपि च भूधातोः अच् प्रत्ययान्तः भवशब्दः अपि सिद्ध्यति। सः तु यत्र चर्चिष्यते तत्र द्रक्ष्यामः। अग्रे कथयति एवं रुद्राण्यादयः इति। नाम अन्येपि शब्दाः सन्ति अत्र पश्यन्तु। रुद्राणी रुद्रस्य पत्नी रुद्राणी। रुद्रशब्दस्य तु अस्माभिः शिवनामसु तत्र पर्यायशब्दाः पठिताः। तर्हि इन्द्र भवशर्व रुद्र इति अस्ति खलु। रुद्र रुद्रशब्दात् अपि तत्र ङीष् अपि च रुद्रशब्दस्य आनुगागमः। रुद्राणी अट्कुप्वाङ् इति णत्वं रुद्राणी इति सिद्धं भवति। तर्हि पार्वत्याः इदमपि एकं नाम। शर्वाणी शर्वः शिवस्य
पर्यायशब्दः पूर्वं पठितः अस्माभिः सविपत्तिकः। अतः शर्वशब्दादपि अत्र इन्द्रवरुण भव शर्व इत्यादि सूत्रद्वारा ङीष् आनुक् च आगमः। शर्वाणि अत्र विणत्वं शर्वाणि इति सिद्ध्यति। अपि च मृडानि इति अग्रे आगमिष्यति। अ, तत्रापि व्याख्याता कथयति इत्यादिषु नाम अग्रे गत्वा पृथक्तया मृड मृडानि इति शब्दस्य व्युत्पत्तिं न कथयिष्यति। अत्र उक्तवान् यत् एवं रुद्राण्यादयः नाम अन्येषु अपि शब्देषु तत्र भवन्तः व्यवस्थां जानन्तु। इन्द्रवरुण भवशर्व रुद्र मृड, तत्र मृडशब्दः अपि सूत्रकारेण पठितः अस्ति। समीचीनं। तर्हि तत्र वस्तुतः मृड् इति धातोः कप्रत्ययं कृत्वा मृडशब्दः सिद्धः भवति शिवार्थे। सोऽपि अस्माभिः पूर्वं पठितः शिवस्य पर्यायशब्देषु। अतः मृडस्य पत्नी मृडानी भवति। अत्रापि ङीष् आनुक् च। एतद् आदौ एव एतदर्थम् उक्तवान् यतः सूत्रस्य प्रसङ्गः तेषु शब्देषु समानस्य एव सूत्रस्य प्रसङ्गः अस्ति इति कारणात्। अग्रे अस्ति सर्वमङ्गला इति। तद्विषये कथयति। सर्वेषां सर्वेभ्यः सर्वेषां वा मङ्गला। चतुर्थी समासः अपि कर्तुं शक्यते। अपि च तत्र षष्ठी समासः अपि कर्तुं शक्यते। तर्हि तत्र आम् तत्र मगी धातोः अलच् प्रत्ययः औणादिकः यः भवति तेन मङ्गलशब्दः सिद्धः भवति। टाप् च भवति मङ्गला इति सिद्ध्यति। सर्वशब्दः सर्वनामशब्दः भवति। तत्र सृ धातोः वन् प्रत्ययः अथवा सर्व इति धातुः अपि एकः पठ्यते। तस्मात् अच् इत्यादि प्रत्ययं च कृत्वा सर्वशब्दः सिद्धः भवति। यदाग्रे आगमिष्यति तदा विस्तरेण चर्चिष्यामः। सद्य तु अत्र समासः ज्ञातश्चेदपि शब्दस्य अर्थः ज्ञातः भवति। सर्वेभ्यः मङ्गला, सर्वेभ्यः तादर्थ्यचतुर्थी वर्तते। नाम सर्वेषां कृते एषा मङ्गलभूता भवति, सर्वेषां मङ्गलं करोति। सः उत्तमः वा भवतु, दुष्टः दैत्यः वा भवतु, दैत्यस्य हननं करोति चेत् तत्रापि दैत्यस्य मङ्गलमेव। उत्तमानां तु मङ्गलं सा करोति एव। अन्यः अपि प्रकारः उक्तः सर्वाणि मङ्गलानि अस्याः इति वा। एवं रीत्या तत्र बहुव्रीहिः अपि आश्रितः। सर्वाणि मङ्गलानि यस्याः। एवं चेत् बहुव्रीहौ सर्वमङ्गलशब्दात् टाप् करणीयः स्यात्। मङ्गला इति, सर्वमङ्गला इति। शिवानी अपि अस्ति खलु महोदय? तत्र यद्यपि इन्द्र वरुण भव शर्व रुद्र मृड हिमारण्य यव यवन मातुलाचार्याणाम् आनुक इत्यत्र शिवशब्दः न पठितः। शिवानी नास्ति अत्र। अतः शिवशब्दात् आनुक् अपि च शिवशब्दात् ङीष् अपि च आनुक् सूत्रेण न विहितः। परन्तु शिवानी इति प्रयोगः क्वचित् सूत्रे श्रूयते वा, स्तोत्रे श्रूयते वा इति अस्ति भवानी शिवानी इति भवानी शिवानी रुद्राणी शिव शिव भवानी इति जपत देव्यपराध देव्यक्षमापराध स्तोत्रे कुत्रचित् वा तो शिवानी इति प्रयोगः प्रसिद्धः। परन्तु तस्य व्युत्पत्तिः सः अपि शब्दः सिद्ध्यति। शिवम् आनयति इति शिवानी। तत्र अनप्राणने इति धातुः। कः धातुः? अनप्राणने। तस्मात् णिजन्तः प्रयोगः आनयति। तर्हि ओ भिन्न रूपेण भिन्ना व्युत्पत्तिः। तर्हि शिवम् आनयति नाम शिवः यः तस्याः पतिः अस्ति तं जीवयति नाम तस्य प्राणाः सन्ति चेत् अस्याः कारणात् सन्ति। अतः शिव इति उपपदे सति
शिवम् आनयति इति अर्थे आनि मूलतः धातु कः अन् अनप्राणने अत्र पश्यन्तु आनयति नी धातु खलु। न न न न न न तत्रैव अवधानं कुर्वन्तु तत्र धातुः अनप्राणने वदामि तस्य णिजन्तः सः प्रयोगः अत्र पश्यन्तु अत्र दृश्यते धातुः अनप्राणने अस्य णिजन्तं पश्यन्तु आनयति आनयतः आनयन्ति कोऽर्थः अर्थात् अनप्राणने इत्यस्य प्राणनं नाम जीवनं तत्र णिच् णिच् यदि आगतः तर्हि कोऽर्थः नाम कारयति इति अर्थः। कारयति नाम प्राणं कारयति जीवनं कारयति या सा शिवानी पार्वती तर्हि शिवम् आनयति इति विग्रहे शिव इति कर्मणि उपपदे आनि इति णिजन्तात् धातोः अन् धातोः णिच् भवति खलु णिचः इ अवशिष्यते अतोपधाय इत्यनेन उपधा वृद्धिः भवति आनि इति णिजन्तः धातुः यदा सम्भवति तदनन्तरं तत्र लट् तिक् इत्यादिकं कृत्वा अत्र पश्यन्तु आन आनि आनयति एवं सिद्ध्यति खलु तर्हि आनि पुनः आगच्छामि तत्र शिव इति कर्मण्युपपदे आनि इति णिजन्तात् धातोः अणप्रत्ययः केन कर्मण्यण इत्यनेन कर्तृर्थे शिव आनि अ ततः अनिडादौ आर्धधातुके प्रत्यये परे णिचः लोपः भवति इति कथयति णेरणिटि तेन आनि इत्यत्र णिचः लोपः भवति तर्हि शिव आन अ शिवान इति जातम् शिवान इति शब्दः अण्णन्तः अतः टिड्ढाणे द्वयसजगने मात्रजगटक्टङ्कैङ्कुर्पः इति सूत्रेण अण्णन्तलक्षणः नीप् भवति स्त्रीत्व विवक्षायाम् अतः शिवान इ यस्य इति चैतन्येन नकारोत्तरवर्तिनः कारस्य लोपः शिवान् इ शिवानी सुप्रत्ययः हल्ङ्यानिनः सोर्लोपः शिवानी शिवान्यौ शिवान्यः एवं प्रकारान्तरेण शिवानी इति शब्दः साधयितुं शक्यः तत्र एषः विचारः मम पूज्य पादेन प्रातः स्मरणीयेन गुरुणा प्रोफेसर् चन्द्रशेखरभट्टवर्येण शब्दान् जानीमहे इत्याख्ये ग्रन्थे विचारितः अस्ति मम कृते च नाम तस्मिन् ग्रन्थे स्थापनात् पूर्वं मम कृते च एवमेव सः विचारः पाठितः अस्ति कक्षायां यथा अद्य अहं भवतां कृते धन्यवादः, बहु सम्यक्। पाठयन् अस्मि अतः तद् अधुना स्मर्यते मया गुरुभ्यो नमः अस्तु अग्रे गच्छामि एवमेव वैयाकरणानां तत्र नाम कस्यापि शब्दस्य व्युत्पत्तिः करणीया क्लेशः नास्ति परन्तु सः प्रयोगः शिष्टः भवेत् इति तु वयम् अपेक्षामहे अग्रे गच्छामः महोदय क्षम्यतां महोदय महोदय अत्र यः चतुर्थी तत्पुरुषं स्वीकृत्य अत्र महोदय दत्ता महोदय तत्र तत्र तदर्थे इत्युक्ते महोदय अथवा योग विभागात् कृत्वा महोदय तथा योगविभागादपि शक्यते योगविभागादपि शक्यते यतोहि तादर्थं महोदय तादर्थं तदर्थे नाम उसके लिए हाँ तदर्थ किन्तु महोदय यदा समासः अस्ति महोदय तदा तदर्थ इत्युक्ते महोदय प्रकृति विकृति भावेन न महोदय सत्यं समासस्य सत्यं कृते सत्यं तादर्थ चतुर्थ्यां प्रकृतिविकृतिभावः अपेक्षितः इति तत्र निर्बन्धः अस्ति तदपि सत्यं परन्तु अस्तु महोदय एवं भवति योगविभागः तु अस्ति एव शस्त्रं योगविभागेन कदाचित् लक्ष्यानुरोधेन प्रकृतिविकृतिभावाभावे अपि नाम प्रकृतिविकृतिभावः नास्ति चेदपि योगविभागबलेन तादर्थे चतुर्थी भवितुमर्हति यतः योगविभागविषये उक्तं तत्र योगविभागः इष्टसिद्ध्यर्थपरकः इति अतः शिष्ट प्रयोग अनुसारेण आ- महोदय आ- अतः सर्वत्र उत्सर्गाः सन्ति चेत् अपवादाः अपि भवन्ति एव व्याकरणभवनं
उत्सर्गापवाद व्यवस्थायामेव निर्मितम् अस्ति सूत्रकारेण। अस्तु, यदि सद्यः प्रकृतिविकृतिभावनिर्बन्धः अत्र न ग्राह्यः तर्हि योगविभागः तु अस्ति एव, अथवा चतुर्थ्यः अन्यः प्रकारः अपि अन्वेष्टुं शक्यः। अस्तु। अस्तु महोदय, धन्यवादः। ततः सर्वमङ्गल इति जातम् अपर्णा इति प्रयोगः अस्ति। न पर्णानि अस्याः, नाम यस्याः पर्णानि न सन्ति। तत्र पर्णशब्दः पत्रवाचकः भवति। वृक्षाः भवन्ति खलु, तेषु वृक्षेषु पर्णाः जायन्ते। पृ धातोः औणादिकः न प्रत्ययान्तः पर्णशब्दः साध्यते। धातृवस्य ज्यतिभ्यो नः इति सूत्रमस्ति, अग्रे पठिष्यते। वृक्षेषु पत्राणि भवन्ति खलु, तर्हि तस्याः पर्णानि सन्ति। कुतः पश्यन्तु, तपस्यन्त्याः नाम तपः कुर्वत्याः पर्णानामपि त्यागात् सा कठोरं तपः चकार इति श्रूयते खलु। तदा सा किमपि न खादति, किमपि न तत्र आहारसेवनं करोति इति भगवतः शिवस्य प्राप्त्यर्थं सा एवं तपः कृतवती। हा, अभीप्सितः वरः प्राप्तः भवेत्, अनुकूलः वरः प्राप्तः भवेत् इति एतदर्थः। अतएव अद्यत्वे श्रावणमासे अत्र उत्तरभारते, प्राय दक्षिणे न ज्ञायते, प्रति सोमवासरम् अत्रत्याः युवत्यः याः उत्तमवरं कामयन्ते निर्जलं निराहारम् उपवासं प्रति सोमवासरं कुर्वन्ति। क्वचित् 16 सोमवासराणामपि प्रथा अस्ति। तथा श्रद्धा काचित्। अतः तादृशी एषा भगवती पार्वती आसीत्, या स्वतपसः कारणात् त्रिभुवनेशं परमेश्वरं शिवं तत्र प्राप्तवती। अतः पर्णानामपि त्यागं कृतवती, भोजनादिकं तु दूरे तिष्ठतु इति। ततः तर्हि न पर्णानि अस्याः इति। हम्म, अथवा तदेव अत्र बहुव्रीहिसमासः स्वीकर्तुं शक्यते। नयोस्त्यर्थानां वाच्यो वाच्योत्तरपदलोपः इति। नयोस्त्यर्थानां तर्हि एवं विग्रहः अत्र वक्तव्यः। अविद्यमानानि पर्णानि यस्याः सा अपर्णा। यथा अविद्यमानः पुत्रः यस्य सः अपुत्रः, तत्र विद्यमान इति उत्तरपदलोपः भवति, बहुव्रीहि च समासः भवति। अनेकमन्यपदार्थे इत्यत्रैव तद्वार्तिकं पठितं भवति। नयोस्त्यर्थानां वाच्यो वाचोत्तरपदलोपः इति। एतत्तु सामान्यतया अर्थकथनपरतया अत्र विग्रहः उक्तः इति अवगन्तव्यम्। उत्तरपदलोपविवक्षा यदि नास्ति तर्हि नयः, नञ् इति, अपि च पर्णानि एतस्य अनेकमन्यपदार्थे इत्यनेनापि बहुव्रीहिः सम्भवति, क्लेशः नास्ति। अतः न पर्णानि यस्याः एवमपि तत्र समासः वक्तुं शक्यः। अपर्ण ततः अस्ति पार्वती इति। पर्वतस्य इयम्, तस्याः पुत्रः हिमाचल क्षन्तव्यं पिता हिमाचलः आसीत् खलु। हिमवत् अस्ति महोदय सः। हा, तदेव तस्य नामान्तरं हिमाचलः, अथवा तस्य सा पुत्री अस्ति इति कथा अस्ति। तत्र पर्व पूर्ण इति धातोः अतच् प्रत्यये, औणादिके अतच् प्रत्यये पर्वत इति शब्दः सिद्धः भवति, अग्रे पठिष्यते। तर्हि पर्वतस्य इदं, तस्येदम् इत्यनेन अण् प्रत्ययः भवति। पर्वत अण् आदिवृद्धि तद्धितेषु च अनादेः इत्यनेन पार्वत अपत्यार्थे तु अपवादत्वात् इञ स्यात्, इतो मनुष्ये इति न मीश्। अस्तु, अत्र कश्चन शास्त्रीयः विचारः। नाम अत्र अपत्यार्थः न आश्रीयते, सम्बन्धार्थः आश्रीयते। तस्य इदं नाम पर्वतस्य इदं, पर्वतस्य इयम्
इदं तु तत्र सामान्यतया सर्वग्रहणाय सर्वनामशब्दः प्रयुक्तः। स्त्रीलिङ्गे चेत् तस्य इयम् इति विवक्षायां तस्येदम् इत्यनेन सूत्रेण पर्वतस्य एषा वर्तते। सा एषा कापि भवितुमर्हति, पुत्री वा या कापि वा। इतिहासप्रसिद्धिः अस्ति यत् पुत्री अस्ति सा। तर्हि पर्वत अण् पार्वत इति जायते, ततः टिड्ढण एतेन ङीपि पार्वती इति सिद्धं भवति। नाम अपत्यार्थं यदि स्वीकुर्मः तर्हि तु तस्यापत्यम् इत्यनेन तु अत इञ, नाम पर्वतशब्दः अकारान्तः अत इञ इत्यनेन इञ स्यात्। तथा चेत् यथा दक्षस्य पुत्रः दाक्षिः, दशरथस्य पुत्रः दाशरथिः, तद्वत् इञ प्रत्ययः स्यात्। पर्वतशब्दात् इञन्तः पार्वती इति स्यात्। ततः इतो मनुष्यजातेः इत्यनेन तत्र ङीष् न स्यात्। कुतः? मनुष्यजातिवाचित्वाभावात्। न ते मनुष्याः न इति अस्य ग्रन्थकर्तुः अभिमतम् अस्ति। ते तु मनुष्यात् भिन्नाः ईश्वरत्वप्राप्ताः अथवा ईश्वरस्थानीयाः ते जनाः सन्ति पार्वत्यादयः। तत्र ङीष् न स्यात्। यदि तु मनुष्याः अस्ति तर्हि तु चिन्ता नास्ति, तत्र तु एवं व्युत्पत्त्यापि शक्यते। यदि अस्मिन् लोके काचित् तादृशी विवक्षा अस्ति तदा तु शक्यते, परन्तु एवं न शक्यते। अतः अत्र तस्यापत्यमिति वक्तुं न शक्यते, तस्येदम् इति वक्तव्यं। ततः अण्णन्तलक्षणः ङीप् कर्तव्यः, तदा पार्वती इति शब्दः साधनीयः इति भावः। ततः कथयति दुर्गा इति। दुःखेन गम्यते, ज्ञायते अस्याम्। नाम जनाः यदा दुःखापन्नाः भवन्ति तदा एव स्मरन्ति खलु ईश्वरम्। अस्याः स्मरणमपि विशेषेण तदा एव कुर्वन्ति। यद्यपि सुखे अपि कुर्वन्ति, परन्तु सुखे ईश्वरस्य स्मरणं क्रियते चेदपि तत्र तथा अवधानं न भवति, फार्मालिटी भवति। कश्चन पुण्यात्मा पूर्वजन्म जन्मार्जितप्रारब्धकर्मानुसारं सुखे अपि ईश्वरं तत्र हृदयेन स्मरति। परन्तु मानवस्य स्वभावः आधिक्येन दृश्यते लोके। यदा दुःखापन्नः भवति तदा एव ईश्वरं स्मरति, अथवा किमपि सविधे न भवति तदा एव याचते। अतः एवमपि दृश्यते भगवत्याः विषये, दुःखेन गम्यते, ज्ञायते। अथवा अत्र पश्यन्तु, दुःखेन दुष्टैः वा गीयते, स्तूयते, एवम् उभयथापि अस्ति। दुष्टाः ते एव भवन्ति खलु ये, यदा तु सुखमासीत् तदा न स्मृतवन्तः, यदा दुःखम् आपन्नं स्वदुष्टकर्मणां फलानुसारं तदा ते गानं स्तुतिम् आरब्धवन्तः। अपि दुःखेन गम्यते, ज्ञायते, नाम तस्याः अनुभूतिः वस्तुतः तथा सरला नास्ति। सा का अस्ति तज्ज्ञातुं तपः करणीयं भवति। एवं सरलतया न ज्ञायते। पुराणेषु तु एका कल्पना उक्ता अस्ति, सः पतिः शिवः, तस्य पत्नी शिवा। वस्तुतः भिन्नं किमपि नास्ति, एकमेव अस्ति। तस्य ईश्वरस्य स्त्रीलिङ्गे इमानि नामानि, नाम यूनिवर्सल् पावर् यद् वर्तते, शक्तिः, ईश्वरः तु एकः एव। तां वयं स्त्रीलिङ्गे शक्तिः इति वदामः, पुल्लिङ्गे ईश्वरः, नपुंसकलिङ्गे ब्रह्म इति वदामः। तस्य अवगमनं तथा सरलं नास्ति, कठिनम् अस्ति। दुःखानि सोढव्यानि भवन्ति, तपः करणीयं भवति, तदा एव ज्ञायते इति विवक्षा। तर्हि तत्र दुःखार्थे दुर् इति उपपदे सति सुदूरोरधिकरणे इति वार्तिकेन डप्रत्ययः भवति इति। ख तर्हि इति नास्ति तत्र। किं नास्ति? ख दुःख इत्यत्र ख इत्यपि अस्ति खलु।
सत्यं सत्यं। तद् दुर् इति दुःखार्थे अपि प्रयुज्यते इति बहवः, विग्रहे तु श्रूयते। ओ विग्रहे दुःखेन गम्यते। आम्, दुर् इत्यस्य दुःखम् इत्यपि अर्थः, एषः विग्रहः। अतः दुर् इति उपपदे परादिसमासः वा? हा, शक्यते वक्तुम् उपपदसमासः प्रायः। हा, उपपदसमासः, यतः एषः तृतीयाध्यायस्य प्रसङ्गः, येन डप् प्रत्ययः क्रियते। तर्हि दुर् इति उपपदे तत्र गम् धातोः डप् प्रत्ययः, डित्तु सामर्थ्यात् अभस्याविडेर्लोपः इति नियमेन टेः इति सूत्रेण गम् इत्यत्र विद्यमानस्य अम् इति भागस्य लोपः। दुर् ग अ, ड एतस्य अ अवशिष्यते, दुर्गा। ततः अजाद्यतष्टात् दुर्गा इति सिद्धं भवति। अपरा व्युत्पत्तिः उक्ता, दुःखेन गीयते, तत्रापि दुर् इति उपपदे गै धातुः भवति खलु, तस्य आदे च उपदेशे शिति इत्यनेन आत्वं भवति, दुर्गा। आतोपसर्गे इत्यनेन अङ् प्रत्ययः भवति, दुर्गा पुनः आतोलोपीति च आलोपः भवति, दुर्ग पुनः टाप् भवति, दुर्गा इति सिद्ध्यति। एवम् अपरः अपि प्रकारः व्युत्पत्तेः उक्तः अस्ति। मृडानि इति साधितं चण्डिका इति विषये। महोदय, आम्, दुर्गतिः इति दुर्गा इति शब्दस्य एव उत्पत्तिः अस्ति वा? कुत्र अस्ति दुर्गतिः? न, अत्र नास्ति, पृच्छन्ती अस्मि। किमिति? दुर्गतिः दुर्गतिः दुःखेन न गच्छति इति न भावः। न न न न न। सा तु दुष्टा चासौ गतिः दुर्गतिः, नाम पुअर् कण्डीषन्, तत्र भिन्नः अर्थः। गम् धातोः क्तिन् प्रत्ययः तत्र भावार्थे नाम क्रियार्थे। तर्हि गतिः नाम गमनं, तर्हि दुष्टा गतिः दुर्गतिः नाम दुरवस्था इति बहवः, तत्र भिन्नः अर्थः, तत्र दुर्गा इति अर्थः न। अस्तु एवम्। महोदय। हा, महोदय तत्रापि महोदय उपपत् समासे कुत्र? न न, तत्र भवति दुर्गति। प्रातिसमासः स्वीकर्तुं शक्यते। अस्तु अस्तु। चण्डते, चण्डिका एतस्य, चडि कोपे इति धातुः, सा कोपम् अपि करोति दुष्टानाम् उपरि। अतः चडि इति धातुः इदित्, इदित्वा नुम् भवति, इदितो नुम् धातुः चण्ड इति जायते। तथा अणुल् त्रिचौ इत्यनेन कर्तृर्थे अणुल् प्रत्ययः भवति, तस्य उ अवशिष्यते, तस्य अका इति आदेशः भवति। ततः चण्ड अक, चण्डक, चण्डक इति जायते, ततः टाप् भवति, अजाद्यतष्टा चण्डक टाप्, चण्डक आ। प्रत्ययस्थात्कात् पूर्वः स्यात् इदाप्यसुप इत्यनेन डकारोत्तरवर्तिनः अकारस्य इत्वं भवति, चण्डिका इति रूपं सिद्धं भवति। हम्म। ततः अम्बिका इति अस्ति। अग्रे पचाद्यचिति किं कथयति? चण्डधातोः अच्, चण्ड बाह्वादिभ्यश्चिति ङीषि चण्डी, अस्तु सः तु भिन्नः विषयः, चण्डी इत्यपि भवति इति। चण्डिकात्यायनि देव्यां हिंस्रकोपनयोषितोः इति अन्यः अपि कश्चन प्रक्षिप्तः श्लोकः अत्र उक्तः, यत्र इमानि अपि नामानि दृश्यन्ते। ततः अम्बिका, अन्यः अन्तिमः शब्दः अम्बिका इति। अम्बा एव अम्बिका। तर्हि तत्र अम्बा एव अम्बिका इति यदि कथयति, तर्हि अम्बा इति शब्दात् स्वार्थे कः प्रत्ययः वक्तव्यः इति चिन्तयामि अहम्। स्वार्थे कन् प्रत्ययः उक्तः अस्ति कुत्र? शब्दकल्पद्रुमे। अम्बा कन्, सर्वप्रातिपदिकेभ्यः स्वार्थे कन् वक्तव्यः इति वार्तिकं दृश्यते एकं। तेन वार्तिकेन अम्बा इत्यस्य यः स्वस्य अर्थः, तस्मिन् अर्थे एव
कन् कन् इति प्रत्ययः भवति अम्बा क ततः कनि परतः कप् प्रत्यये ह्रस्वः भवति किमस्ति तत् सूत्रम् केणः केणः कप् प्रत्यये परतः अणः ह्रस्वः भवति अम्बा इत्यत्र विद्यमानस्य आकारस्य ह्रस्वः भवति अम्ब क अम्बक इति जायते पुनः इत्थं भवति अकारस्य इत्थं भवति अम्बिका अम्बिक टाप् अम्बिका इति सिद्ध्यति अम्बा शब्दः तु मातुः अर्थे प्रसिद्धः अम्ब्यते स्नेहेन उपगम्यते इति अभिगतौ इति धातोः घञ् प्रत्ययान्तात् टाबन्तः अम्बा शब्दः साधितः दृश्यते यदा सः शब्दः आगमिष्यति तदा तद्विषये चर्चां करिष्यामः इति 17 नामानि उमायाः वर्तन्ते अद्यतनपाठमादाय कोऽपि प्रश्नश्चेत् वदन्तु मन्यः महोदय अंबिका अपि च चंडिका इति अन्यो महोदय यः ह्रस्व इकारः हम्म। एकमेव सूत्रेण तत्र विहितं अम्बिका महोदय। इत्यत्र तत्र एतदस्ति खलु एकं सूत्रम् यकपूर्वायाः उदीचामातस्थाने यकपूर्वायाः यकपूर्वायाः नाम यकारककारात् पूर्वम् आकारस्य स्थाने आगतः यः अकारः तस्य विकल्पेन इत्वं भवति यथा आर्यक आर्यिका इति रूपद्वयं सिद्ध्यति तद्वत् अत्रापि अम्बका अम्बिका इति रूपद्वयं स्यात् इति भावयामि यतः उदीचामातस्थाने यकपूर्वायाः इत्यस्य सूत्रस्य अत्र निमित्तानि सर्वाणि सन्ति अतः कृत्वा वदामि अहम् एकवारं तत्सूत्रमपि पश्यतु महोदय अस्तु महोदय अस्तु एवम् एवम्। धन्यवादः। अन्यः कोऽपि प्रश्नः मान्यः अस्तु तर्हि मङ्गलं कुर्मः वा महोदय आम् महोदय आम् भवतः गुरुवर्यस्य पुस्तकं किमिति उक्तवान् किल किमस्ति तत् आं मन्ये सा तत् एकक्षणं दर्शयामि शब्दान् जानीमहे ओ इति एवम् अस्तु अस्तु अहं दर्शयन् अस्मि तदनैव दर्शयामि पश्यन्तु दृश्यते आं महोदय दृश्यते आम् संस्कृत आम् एतत् किं भवति अस्तु स्म यदा वयं छात्राः आस्म तदा प्रतिवर्षं किञ्चित् किञ्चित् नाम लघुपुस्तकरूपेण एवं किञ्चित् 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 एवं प्रकाश्यते स्म संस्कृतभारती जनाः एतत् कार्यं यदा दृष्टवन्तः तर्हि सर्वं मेटीरियल् याचितवन्तः यत् भवन्तः तत्र यच्छन्तु वयं तत्र एकं ग्रन्थं निर्माय प्रकाशयामः अतः ते प्रकाशितवन्तः संस्कृतभारत्यां सुगमतया उपलब्धः एषः ग्रन्थः एतादृश अनुकरणं कृत्वा मयापि एकः ग्रन्थः निर्मितः शब्दावधानम् तत्र न शैली एषा एव परन्तु शब्दाः भिन्नाः सन्ति मेटीरियल् भिन्नम् अस्ति तत्र अपि रोचकाः विचाराः शब्दसाधुत्वसम्बद्धाः सन्ति मन्ये आं महोदय तदपि पाठयतु महोदय अग्रे यदि शक्यते अवश्यम् अवश्यम् महोदय पुस्तकस्य कवर् स्थापयतु महोदय समूहे। अस्तु अवश्यम् अवश्यम् धन्यवादः। महोदय अम्ब इति धातु अपि अस्ति वा अम्ब हम्म। स्यात् ततः अम्बा इति वा अम्ब्यते इति अस्ति अम्ब अम्ब धातुः तत्र शब्दार्थकः अस्ति अभिशब्दे धातुकः अस्ति अभिशब्दे इदित्वान्नुमागमः भवति भुवादिगणस्थः एव अस्ति शब्द करना आमां तस्य अम्बते अथवा अम्बेते महोदय अम्बेते बहवः शब्द अर्थाः अपि किमिति
धातवः भाव अर्थ अपि अस्ति न महोदय, अतः तत्र हाँ स्नेह इति अर्थे महोदय अम्ब इति। हाँ। स्नेह इत्यपि अस्ति वा तद् न न न तद् अभि धातुः शब्दार्थकः एव, परन्तु यदा अम्ब्यते स्नेहेन उपगम्यते इति, वस्तुतः एषः शब्दकल्पद्रुमकारः तु गतिम् इति अर्थं लिखति, अभिगतौ इति लिखति सः। अतः धातूनाम् अनेकार्थत्वं स्वीकृत्य युक्तः अर्थः यः अपेक्षितः सः स्वीकर्तुं शक्यते, क्लेशः नास्ति। यतः अस्तु महोदय। धातूनां निर्देशः साक्षात् धातुपाठे पाणिनिना न कृतः वर्तते। पाणिनिना तु धातवः लिखिताः तावदेव, परन्तु धातवः अनेकार्थकाः भवन्ति इति पाणिनिना ध्वनितम् अस्ति। तस्य अनुशासनं दृष्ट्वा ज्ञायते। क्वचित् उपसर्गवशात् धातोः अर्थभेदः भवति, क्वचित् तद् विनापि धातूनाम् अर्थभेदः भवति। अकर्मकाच्च सकर्मकाच्च एवं न, अथवा स्पर्धायामानः, स्पर्धार्थे हुए धातुः यदा भवति तदा आत्मनेपदम्, एवं सर्वं पाणिनिना ध्वनितमस्ति। भीमसेनः इत्याख्यः कश्चन प्रसिद्धः विद्वान् जातः पश्चात्, सः लिखितवान् भूसत्तायाम् एधवृद्धौ इति प्रयोगान् दृष्ट्वा सः प्रसिद्धान् अर्थान् लिखितवान्, परन्तु ते एव अर्थाः इति नास्ति, अर्थाः तु अनेकाः अनेके एव भवन्ति। सम्यक् तर्हि अनेकः इत्यपि समीचीनमेव महोदय, खलु? वस्तुतः संख्यावाचकः एकशब्दः विवक्षितश्चेत् अनेकः इति एकवचने एव प्रयोक्तव्यः। क्षणमेकम्। यतोहि न एकः यस्य, सः अनेकः। संख्यावाचकः एकशब्दः विवक्षितश्चेत् कदापि बहुवचनं न भवति, अतएव सूत्रकारः अनेकम् अन्यपदार्थे इति कथयति, अनेकानि अन्यपदार्थे इति न कथयति। यदि बहुवचनमस्ति तर्हि तत्र एकशब्दः संख्यावाचकः न भिन्न अर्थवाचकः, यथा एकशब्दस्य मुख्यः इत्यपि अर्थः भवति, अन्यः इत्यपि अर्थः भवति, प्रथमः इत्यपि अर्थः भवति, एवं बहवः अर्थाः भवन्ति। एवं खलु? आम्। अपि च तत्र अगस्त 15 दिनाङ्कात् अनन्तरं वैयाकरणभूषणसारः इति ग्रन्थः मया आरप्स्यते। तत्र यदि भवत्सु केऽपि इच्छन्ति अथवा भवतां परिचिताः इच्छेयुः तर्हि तान् सूचयितुं शक्नुवन्ति। आरम्भात् धात्वर्थप्रकरणादारभ्य सः ग्रन्थः आन्तं पाठयिष्यते इति अस्ति। सामान्यतया उक्तवान्, समूहे अपि तद्विषये सूचनां स्थापयिष्यामि। अस्तु मङ्गलाचरणं कुर्मः। यस्य ज्ञानदया सिन्धोरगाधस्यानघागुणा सेव्यतामक्षयो धीराः सश्रियेजामृताय च। एवञ्च अमरकोशः इत्याख्यस्य ग्रन्थस्य एषः 37 पाठः प्रथमकाण्डस्य स्वर्गवर्गस्य सम्पन्नः। अग्रिमे पाठे अग्रिमं विषयम् आदाय उपस्थितः भविष्यामः। तावता नमो वः।